नमस्काराः। अस्याम् EPG पाठशालायां सर्वेषां स्वागतम्। अहं गोपालप्रसादशर्मा, श्री लाल बहादुर शास्त्री राष्ट्रीयसंस्कृतविद्यापीठे वेदविभागे सहायकाचार्य पदे अस्मि। वेदाः अस्माकं प्राणभूताः। यथा च उक्तं, विना वेदं विना गीतां विना रामायणीं कथां विना कविं कालिदासं भारतं नहि। मम पाठ्यांशस्य विषयः ऋग्वेदभाष्यभूमिकायाः परिचयः। पाठ्यांशतत्त्वानि सन्ति: वेदानां परिचयः, ऋग्वेदस्य स्वरूपं, ऋग्वेदस्य भाष्याणां परिचयः, ऋग्वेदस्य सायणभाष्यस्य परिचयः, ऋग्वेदभाष्यभूमिकाकर्तुः सायणाचार्यस्य परिचयः। विदितमेवेदं यद् विश्वस्य सर्वासु प्राचीनसभ्यतासु प्राचीनसंस्कृतिषु च भारतीयसंस्कृतेः प्रमुखं स्थानं विद्यते। भारतीयसंस्कृतिः तावता कालेन वर्तते यावता अन्यासां सभ्यतानां प्रादुर्भावो नासीत् इति समेषां विचारकाणां सम्मतिः। तत्र भारतीयसंस्कृतिः कियत् प्राचीना इति विषये विदुषां वैमत्यम् अस्ति। भारतीयसभ्यता कियत् प्राचीना इति विषये न शक्यते ज्ञातुं तस्याः सभ्यतायाः प्रमुखशास्त्रेभ्यः ऋते। अतः भारतीयसंस्कृतिसभ्यतयोः सम्यक् ज्ञानाय तानि शास्त्राणि आवश्यकानि। तेषु शास्त्रेषु प्रमुखं शास्त्रं वेदः अस्ति। वेद एव सृष्टेः प्रथमा वाणी। वेदशब्दस्यार्थः: वेदः केन निर्मितः, कस्मै उपदिष्टः इत्यत्र विविधाः विचाराः सन्ति। मीमांसकानां मते अपौरुषेयं वाक्यं वेदः। वेदः परमेश्वरस्य श्वासरूपाः। उक्तम् अपि यस्य निःश्वसितं वेदाः इति। अतः एतन्न मन्तव्यं यत् सृष्टेरनन्तरं वेदानां रचना जाता इति, अपि तु वेदानुसारी सृष्टिः सृष्टिकर्त्रा कृता। वेदो हि न कस्यापि रचना, मानवेभ्यो ज्ञानप्रदानाय एव वेदाः वर्तन्ते। गुरुमुखोच्चारणानोच्चारणपरम्परया हि वेदाः इदानीं पर्यन्तं रक्षिताः सन्ति। अतः श्रुतपरम्परया वेदस्य अपरन्नाम श्रुतिः इत्यपि वर्तते। वेदस्य लक्षणं: वेदो हि धर्ममूलम् अस्ति। मनुना उक्तं, वेदोऽखिलो धर्ममूलं। सायणाचार्येण वेदस्य लक्षणं कृतं इष्टप्राप्त्यनिष्टपरिहारयोः अलौकिकम् उपायं यो ग्रन्थो वेदयति स वेदः इति। वेदशब्दो हि विदज्ञाने, विदलृलाभे, विदसत्तायां, विदविचारणे इति चतुर्भिः धातुभिः व्युत्पाद्यते। आधुनिकभाष्यकारेण श्री दयानन्दस्वामिना अपि स्वकीये ऋग्वेदादिभाष्यभूमिकायां विदन्ति, जानन्ति, विद्यन्ते, भवन्ति, विदन्ति सर्वा सत्यविद्या यैः येषु वा स वेदः इति कथितं। वेदः अपौरुषेयः, नित्यः, कालातीतश्च इति निश्चेतुं शक्यते। वेदपदत्वेन तु संहिता, ब्राह्मणम्, आरण्यकम्, उपनिषद् इति चतुर्णां ग्रन्थानां बोधो भवति। चत्वारो वेदाः सन्ति। ते च ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदश्च। महर्षिणा कात्यायनेन कथितं मंत्रब्राह्मणयोर
वेदनामधेयम्। वेदाध्ययनविषये महाभाष्ये कथितं ब्राह्मणेन निष्कारणो धर्मः षडङ्गो वेदोऽध्येयो ज्ञेयश्च। वेदस्य महत्त्वम् अस्मिन् श्लोके वर्णितं। प्रत्यक्षेणानुमित्या वा यस्तूपायो न बुध्यते एनं विदन्ति वेदेन तस्माद् वेदस्य वेदता। ऋग्वेदस्य परिचयः। ऋचां समूहः ऋग्वेदः। सृष्टुत्पत्तिकाले वेदः एकः एव आसीत्। भगवता कृष्णद्वैपायनव्यासेन द्वापरयुगस्य अन्ते मानवबुद्धिसामर्थ्यम् अध्ययनसौकर्यञ्च अभिलक्ष्य एकस्य एव वेदस्य ऋग्यजुस्सामाथर्वरूपेण 4 विभागाः कृताः। ऋग्वेदे मण्डलक्रमेण 10 मण्डलानि वर्तन्ते। 28,100 सूक्तानि च। अष्टकक्रमेण 8 अष्टकाः 64 सन्ति। प्रत्येकस्मिन् अष्टके 8 अध्यायाः सन्ति। चरणव्यूहानुसारं ऋग्वेदे 80,500 मन्त्राः सन्ति। ऋग्वेदस्य शाखाः। ऋग्वेदस्य 21 शाखाः आसन्, परमद्य न सर्वाः उपलभ्यन्ते। अद्य ऋग्वेदस्य 4 शाखाः प्राप्यन्ते। तासां नामानि शाकलशाखा, वाष्कलशाखा, आश्वलायनशाखा, शाङ्खायनशाखा। ऋग्वेदभाष्यकाराणां परिचयः। वेदेषु निहितानां तत्त्वानां ज्ञानार्थं मन्त्राणां व्याख्यानं कर्तुं निरुक्तादिशास्त्राणां रचना जाता। वेदविहितविषयप्रतिपादनार्थं वेदभाष्याणां रचना विविधैः विद्वद्भिः कृता। स्कन्दस्वामी ऋग्वेदसंहितायाः सर्वप्रथमः भाष्यकारः स्कन्दस्वामी गुजरातप्रदेशस्य वल्लभीवास्तव्यः आसीत्। अस्य पितुर्नाम भर्तृध्रुवः इति आसीत्। स्कन्दस्वामी शतपथब्राह्मणस्य भाष्यकारस्य हरिस्वामिनः गुरुः आसीत्। हरिस्वामिनो भाष्यस्य रचनाकालः 38,600 ख्रीष्टाब्दः इति मन्यते। अतः स्कन्दस्वामी तत्पूर्ववर्ती आसीत् इति वक्तुं शक्यते। अस्य भाष्ये ऋग्वेदस्य प्रत्येकस्य सूक्तस्यादौ सूक्तस्य ऋषेः देवतायाश्च उल्लेखो दृश्यते। निरुक्तादीनाम् उद्धरणमपि अत्र समुपलभ्यते। भाषा सरला अस्ति। स्कन्दस्वामिनो भाष्यं 4 यावद् अस्ति। वेङ्कटमाधवः ऋक्संहितायां वेङ्कटमाधवस्य सम्पूर्णं भाष्यं प्राप्यते। अस्य पितुर्नाम वेङ्कटाचार्यः, मातामहस्य नाम भवगोलः, मातुश्च नाम सुन्दरी आसीत्। अस्य अनुजस्य नाम सङ्कर्षणः आसीत्। अयं चोलदेशवास्तव्यः आसीत्। अस्य समयः 1300 पूर्वम् इति विद्वद्भिः मन्यते। आनन्दतीर्थः द्वैतसिद्धान्तप्रवर्तकः मध्वाचार्यः एव आनन्दतीर्थ इति नाम्ना परिचितः अस्ति। अस्य आविर्भावकालो 35,1300 विक्रमसंवत्सरः मन्यते। अयम् अनेकान् ग्रन्थान् रचयामास। ऋग्वेदस्य प्रथममण्डलान्तर्गतानां केषाञ्चिन् मन्त्राणाम् आनन्दतीर्थस्य व्याख्यानं लभ्यते। आनन्दतीर्थो वैष्णवः आसीत्। तन्मते सर्वे वेदाः सर्वाणि शास्त्राणि च पूर्णपुरुषस्य नारायणस्य प्रतिपादनं कुर्वन्ति। दयानन्दसरस्वती गुजरातप्रदेशान्तर्गत टङ्कानगरे 24,000
शततमे ख्रीष्टाब्दे लब्धजन्मा सामवेदी औदीच्यब्राह्मणः दयानन्दसरस्वती प्रसिद्धभाष्यकारेषु अन्यतमः। अस्य पितुर्नाम कर्षणजी लालजी इति आसीत्। मातुर्नाम यशोदाबाई इति आसीत्। आदौ अस्य नाम मूलशङ्करः इति आसीत्। अयं विरजानन्दयतीश्वरस्य शिष्यो भूत्वा सन्न्यासदीक्षां स्वीकृत्य दयानन्दस्वामीति नामावाप। अध्ययनसमाप्त्यनन्तरं वेदविद्यायाः प्रचारप्रसारार्थं गुरुणा उपदिष्टः। 5सप्तत्यधिक-1800तमे ख्रीष्टाब्दे अप्रैलमासस्य 12 दिनाङ्के दयानन्दस्वामी आर्यसमाजस्य प्रतिष्ठां कृतवान्। वेदभाष्यस्य क्रमे तेन लिखितं संस्कृतप्राकृताभ्यां यद् भाषाभ्याम् अन्वितं शुभं मन्त्रार्थवर्णनञ्चात्र क्रियते कामधुङ्मया। स्वामिनां भाष्याणि संस्कृतप्राकृतभाष्याभ्यां रचितानि सन्ति। एतेषु भाष्येषु मन्त्राणाम् अर्थाः वर्तन्ते। येषां भाष्येषु एकेश्वरवादस्य प्रतिष्ठा दृश्यते। ऋग्वेदभाष्यभूमिकायाः समापने ग्रन्थसङ्केतविषयरूपेण एभिः उक्तम्। मन्त्रार्थभूमिका ह्यत्र मन्त्रस्तस्य पदानि च पदार्थान्वयभावार्थाः क्रमाद्बोध्या विचक्षणैः। दयानन्दस्य भाष्येषु मन्त्रः, मन्त्रस्य पदपरिचयः, पदानाम् अर्थाः, अन्वयः, भावार्थाः इत्येते विषयाः क्रमेण वर्णिताः सन्ति। ऋग्वेदस्य 7ममण्डलान्तर्गत द्वितीयसूक्तस्य द्वितीयमन्त्रं यावत् एव दयानन्देन भाष्यं रचितं। ततः अयं 83अधिक-1800तमे ख्रीष्टाब्दे अक्टूबर मासस्य 30तमे दिनाङ्के दीपावल्यां निर्वाणम् अवाप्य इहलीलां त्यक्तवान्। ऋग्वेदभाष्यभूमिकायाः परिचयः। सायणाचार्येण प्रत्येकस्य वेदभाष्यारम्भे वैदुष्यपूर्णा भूमिका लिखिता वर्तते। तत्र भूमिकासु ऋग्वेदभाष्यभूमिका सर्वाधिका उपयोगिनी वर्तते। तत्र वेदेषु ऋग्वेदस्य अभ्यर्हितत्वं, यजुर्वेदस्य प्रथमव्याख्यानस्य औचित्यं, वेदास्तित्वविचारः, मन्त्रभागस्य प्रामाण्यं, मन्त्रेषु अर्थबोधकता अस्ति न वा इत्यस्य विचारः, विधिभागस्य प्रामाण्यविचारः, अर्थवादभागस्य प्रामाण्यविचारः, वेदापौरुषेयत्वं, मन्त्रब्राह्मणयोः लक्षणं, ऋक्सामयजुषां लक्षणविचारः, वेदाध्ययनविचारः, वेदाध्ययनस्य अदृष्टार्थत्वं, दृष्टार्थत्वञ्च, अध्ययनविधेः अर्थावबोधपर्यन्तता, अध्ययनविधेः अक्षरप्राप्तिपर्यन्तता, वेदार्थज्ञानस्य प्रशंसा, अज्ञाननिन्दा च, वेदस्य अनुबन्धचतुष्टयं, वेदस्य शिक्षादीनि षडङ्गानि इत्यादयो विषयाः ऋग्वेदभाष्यभूमिकायां प्रतिपादिताः सन्ति। सायणाचार्यस्य परिचयः। वेदभाष्यकारेषु सायणाचार्यस्य स्थानं सर्वोपरि विद्यते। 4 वेदेषु अस्य भाष्यं समुपलभ्यते। अयं महानुभावः बुक्कमहीपतेः आज्ञया तथा च स्वभ्रातुः माधवाचार्यस्य प्रेरणया वेदभाष्यरचनायां प्रवृत्तः अभवत्। तदेवोक्तं तैत्तिरीयसंहितायाः भाष्योपक्रमणिकायां यत्कटाक्षेण तद्रूपं दधद बुक्कमहीपतिः आदिशन् माधवाचार्यं वेदार्थस्य प्रकाशने। सप्राह नृपतिं राजन् सायणार्यो ममानुजः सर्वं वेत्त्येष वेदानां व्याख्यातृत्वे नियुज्यताम्।
इत्युक्तो माधवार्येण वीरो बुक्कमहीपतिः अन्वशात् सायणाचार्यं वेदार्थस्य प्रकाशने। ये पूर्वोत्तरमीमांसे ते व्याख्यायाति संग्रहात् कृपालुस्सायणाचार्यो वेदार्थं वक्तुमुद्यतः। सायणाचार्यस्य पितुर्नाम मायणः, मातुर्नाम श्रीमती आसीत्। सः गोत्रेण भारद्वाजो बभूव। कृष्णयजुर्वेदस्य तैत्तिरीयशाखाध्यायी बौधायनश्रौतसूत्री च आसीत्। तस्य द्वौ भ्रातरौ वेदशास्त्रसम्पन्नौ आस्ताम्। तयोः ज्यायान् माधवाचार्यः विजयनगरसाम्राज्यसंस्थापकानां महाराजाधिराज हरिहराणां मन्त्रिमूर्धन्यः आसीत्। कनीयान् भोगनाथः सङ्गमनरपतेः नर्मसचिवः कमनीयकाव्यकलाकुशलः आसीत्। सायणाचार्यस्य त्रयः पुत्राः अभवन्: कम्पणो, मायणः, शिङ्गणश्च। कम्पणः सङ्गीतकलासम्पन्नः आसीत्। मायणः गद्यपद्यरचनापटुः आसीत्। शिङ्गणश्च वेदविद्यासम्पन्नः विकृतिपाठी चासीत्। सायणाचार्यः आन्ध्रदेशीयः आसीत्। सायणाचार्यस्य समयः: सायणाचार्यकृत वेदभाष्याणां परिशीलनेन तस्य समयस्य निर्धारणं कर्तुं शक्यते। सायणाचार्यः बुक्कमहीपतेः राजसभायाम् आसीत्। 641300तमख्रीष्टाब्दतः 8सप्तत्यधिकत्रयोदशशततमख्रीष्टाब्दं यावत् राजसभायाम् आसीत्। तथा तदादेशेनैव भाष्यं लिखितुं प्रयत्नं चकार इति ज्ञायते। सायणाचार्यकृत भाष्यपुष्पिकायाम् एवं लिखितं दृश्यते इति श्रीमद्राजाधिराज परमेश्वर वैदिकमार्गप्रवर्तक श्री वीरबुक्क साम्राज्यधुरन्धरेण सायणाचार्येण विरचिते माधवीय वेदार्थप्रकाशे ऋक्संहिताभाष्ये प्रथमाष्टके प्रथमोऽध्यायः इति। अतो बुक्कमहीपतेः काले सायणाचार्यः आसीत् इति निश्चेतुं शक्यते। सायणस्य गुरवः सायणाचार्यस्य त्रयो गुरवः आसन्। प्रथमो विद्यातीर्थः, द्वितीयो भारतीतीर्थः, तृतीयः श्रीकण्ठः। एतेषु विद्यातीर्थः तपस्वी यतिराजः परमात्मतीर्थानां शिष्यश्च बभूव। विद्यावैभवप्रभावेण एव विद्यातीर्थं महेश्वरस्य अवतारत्वेन सायणाचार्यः वर्णयति सर्वेषां भाष्याणामुपक्रमे। यस्य निःश्वसितं वेद यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरं। भारतीतीर्थः शृङ्गेरीपीठस्थो गुरुः आसीत्। काञ्चीस्थ शासनपत्रे सायणः श्रीकण्ठम् आत्मनो गुरुं निर्दिशति। वेदभाष्याणां पौर्वापर्यं सायणाचार्यः कृष्णयजुर्वेदीय तैत्तिरीयशाखाध्यायी आसीत्। अतः सायणाचार्येण तैत्तिरीयसंहितायाः आदौ व्याख्यानं कृतम्। ऋग्वेदस्य प्राथम्यं सर्ववेदाध्ययन तत्पारायण ब्रह्मयज्ञ जपादौ अस्ति। ऋग्वेदस्य अभ्यर्हितत्वम् अस्त्येव, परञ्च यज्ञस्य मात्रां विमिमीत उत्वः यजुर्यजतेः इति यास्ककृत निर्वचनेन च यजुर्वेदस्य यागनिष्पादकत्वं विद्यते। यजुर्वेदस्य प्रथमव्याख्याने को हेतुः इत्यत्र स्वयमेव ऋग्वेदभाष्यभूमिकायां सायणाचार्येण लिखितम्। एवं सति अध्वर्युसम्बन्धिनि यजुर्वेदे निष्पन्नं यज्ञशरीरम् उपजीव्य तदपेक्षितौ स्तोत्रशस्त्ररूपौ अवयवौ इतरेण वेदद्वयेन पूर्येते इति उपजीव्यस्य यजुर्वेदस्य
प्रथमतो व्याख्यानं युक्तं। यजुर्वेदः कृष्णशुक्लभेदेन द्विविधः। कृष्णयजुर्वेदस्य 86 शाखाः आसन्। तैत्तिरीया शाखा सायणाचार्यस्य अभूत्। अतः स्वकीयत्वेन अस्याः शाखायाः व्याख्यानं सायणाचार्येण प्रथमतो विरचितं। ततः ऋग्वेदस्य व्याख्यानं विरचितं। यजुर्वेदस्य व्याख्यानानन्तरं ऋग्वेदभाष्यस्य औचित्यं सायणाचार्येण इत्थं निगदितम्। आध्वर्यवस्य यज्ञेषु प्राधान्याद् व्याकृतः पुरा यजुर्वेदोऽथ हौत्रार्थं ऋग्वेदो व्याकरिष्यते। सामानि ऋगाश्रितानि भवन्ति। ऋग्व्याख्यानानन्तरं तदाश्रितं सामवेदं सायणः व्याकरोत्। ततः काण्वसंहितायाः भाष्यं कृतम्। अथर्ववेदस्य व्याख्यानं संहिताभाष्याणाम् अन्ते कृतं। सायणाचार्येण ब्राह्मणानाम् अपि केषाञ्चित् प्रसिद्धानां व्याख्यानानि निबद्धानि। तैः आरण्यकद्वयस्य व्याख्यानम् अपि कृतं। सायणाचार्येण अधोलिखितानां संहितानां व्याख्यानं कृतं। तैत्तिरीयसंहिता कृष्णयजुर्वेदीया, ऋग्वेदसंहिता, सामवेदसंहिता, काण्वसंहिता शुक्लयजुर्वेदीया, अथर्ववेदसंहिता। सायणाचार्येण व्याख्यातानि ब्राह्मणानि। तैत्तिरीयब्राह्मणं कृष्णयजुर्वेदस्य, ऐतरेयब्राह्मणं ऋग्वेदस्य, ताण्ड्यमहाब्राह्मणम् अथवा पञ्चविंशब्राह्मणं सामवेदस्य, षड्विंशब्राह्मणं सामवेदस्य, सामविधानब्राह्मणं सामवेदस्य, आर्षेयब्राह्मणं सामवेदस्य, देवताध्यायब्राह्मणं सामवेदस्य, उपनिषद्ब्राह्मणं सामवेदस्य, संहितोपनिषद्ब्राह्मणं सामवेदस्य, वंशब्राह्मणं सामवेदस्य, शतपथब्राह्मणं शुक्लयजुर्वेदस्य। आरण्यके ययोः व्याख्यानं सायणाचार्येण कृतं। तैत्तिरीयारण्यकं कृष्णयजुर्वेदस्य, ऐतरेयारण्यकं ऋग्वेदस्य। सायणाचार्यो बहून् ग्रन्थान् रचयामास। ते ग्रन्थाः तत्तच्छास्त्रविषये उपकारकाः सन्ति। ते ग्रन्थाः अधोलिखिताः सन्ति। सुभाषितसुधानिधिः, प्रायश्चित्तसुधानिधिः, अलङ्कारसुधानिधिः, धातुवृत्तिः, पुरुषार्थसुधानिधिः, आयुर्वेदसुधानिधिः, यज्ञतन्त्रसुधानिधिः। वेदानुशीलने सायणाचार्यस्य महत्त्वम्। वेदानुशीलने परम्परायाः महत्त्वं वर्तते। निरुक्तकारेण यास्केनापि मन्त्रार्थविचारप्रसङ्गे परम्परायाः महत्त्वं प्रतिपादितम्। अयं मन्त्रार्थचिन्ता भ्यूहोऽपि श्रुतितोऽपि तर्कतो न तु पृथक्त्वेन मन्त्राः निर्वक्तव्याः, प्रकरणश एव तु निर्वक्तव्याः। न ह्येषु प्रत्यक्षम् अस्ति अनृषेः अतपसो वा पारोवर्यवित्सु तु खलु वेदितृषु भूयो विद्यः प्रशस्यो भवति इत्युक्तं पुरस्तात् इति निरुक्ते। अयम् आशयः मन्त्राणाम् अर्थाः मन्त्रार्थाः, तेषां चिन्ता तस्याः अभ्यूहः वितर्कणा भवति। मन्त्रार्थः वितर्कयितुं शक्यते इति स्पष्टमेव। स च अर्थः श्रुतितः श्रुतेः आधारेण तर्कतो वा अभ्यूहितव्यः। कदाचित् अपि मन्त्राः पृथक्त्वेन न निर्वाच्याः। प्रकरणम् अनुसृत्य एव ते निर्वचनीयाः। याज्ञं, दैवतम्, अध्यात्मम्, इतिहासः चेति 4 प्रकरणानि भवन्ति। मन्त्रेषु ऋषिभिन्नस्य अतपसो वा प्रत्यक्षम् अर्थदर्शनं नास्ति। ये एतेषु उपदेशेन परोवरभावेन मन्त्रार्थान् संजानन्ति ते पारोपर्यविदः। तेषु बहुश्रुत एव कश्चित् प्रशंसायाः पात्रम्। ऋग्वेदस्य प्रथमाष्टकस्य व्याख्यानक्रमे सायणाचार्येण
व्याकरणप्रक्रियायाः निदर्शनं विस्तरेण कृतं। पुनरुक्तेः भयात् अग्रिमेषु अष्टकेषु व्याकरणप्रक्रियायाः विस्तरः न कृतः। आवश्यकानां सूत्राणां यत्र तत्र उल्लेखः कृतः। येषां मन्त्राणां निरुक्तकारेण यास्केन व्याख्यानं कृतं तेषां समेषां मन्त्राणां व्याख्यानानि सायणाचार्येण अविकलरूपेण स्वव्याख्यानक्रमे उद्धृतानि। सायणाचार्येण प्रत्येकस्य महत्त्वपूर्णस्य शब्दस्य व्युत्पत्तिः, सिद्धिः, स्वराघातस्य वर्णनं पाणिनीयसूत्रैः यत्र तत्र प्रातिशाख्यस्य साहाय्येन च सुष्ठु प्रतिपादितम्। अपि च प्राचीनभाष्यकाराणां स्कन्दस्वामी वेङ्कटमाधवादीनाम् अर्थाः प्रसङ्गानुसारं गृहीताः। कल्पसूत्राणाम् उपयोगो विस्तरेण कृतः। सायणाचार्यो यज्ञविधानेन सम्यक् परिचितः आसीत्। कल्पशास्त्रसम्बद्धानां तथ्यानां वर्णनं यथावकाशं सर्वत्र कृतं। सूक्तव्याख्यानस्य आदौ एव सर्वत्र ऋषिच्छन्दोदैवत विनियोगानां वर्णनं सोद्धरणं दत्तम्। येषां मन्त्राणां व्याख्यानक्रमे आख्यायिकानां वर्णनम् आवश्यकम् आसीत् तेषां मन्त्रसम्बद्धानाम् आख्यायिकानां सर्वत्र स्वभाष्ये वर्णनं कृतं। सायणाचार्यः मीमांसकः अपि आसीत् इति ऋग्वेदभाष्यभूमिकायाः अध्ययनेन स्पष्टं भवति। ऋग्वेदभाष्यभूमिकायाम् अध्ययनविधेः वर्णनक्रमे भट्टमत-गुरुमतयोः सन्निवेशः पूर्णरूपेण दृश्यते। सर्वेषां वेदभाष्याणाम् आरम्भे सायणाचार्येण उपोद्घातरूपेण वेदस्य पौरुषेयत्वापौरुषेय सार्थकत्वानर्थकत्वादि निबन्धनं कृतं। वेदानाम् अवश्यं ज्ञातव्या विषयाः निबद्धाः। वेदार्थतत्त्वज्ञस्य भूयसी प्रशंसा श्रूयते। अतः वेदार्थज्ञानम् आवश्यकम्। मनुना उक्तं वेदशास्त्रार्थतत्त्वज्ञो यत्र तत्राश्रमे वसन् इहैव लोके तिष्ठन् स ब्रह्मभूयाय कल्पते। सेनापत्यञ्च राज्यञ्च दण्डनेतृत्वमेव च सर्वलोकाधिपत्यञ्च वेदशास्त्रवितर्हति। विषयसङ्ग्रहः। वेदः अस्माकं भारतीयानां प्राणभूतः। मन्त्रब्राह्मणयोर्वेदनामधेयम् इति आपस्तम्भपरिभाषायां प्रतिज्ञापरिशिष्टे अन्यत्रापि कथितम्। अस्मिन् पाठ्यांशे मया ऋग्वेदभाष्यभूमिकायाः परिचयः दत्तः। नमस्कारः।